व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य सप्तमाध्यायस्य द्वितीयपादस्य विचारः प्रचलति। अद्य पूर्वम् आनेमुख इति सूत्रविषये विचारः प्रवर्तते। तत्र तावत् आनेमुख इति सूत्रं काशिकाग्रन्थे कथं व्याख्यातम् इति पूर्वं विचार्यते। इदं सूत्रं कथयति आने परतः अंगस्य अतः मुगागमः भवति। यदा पचमानः इति प्रयोगः वर्तते। पच धातोः लट् लकारः लटः शत्रुस्थानः प्रथमासमानाधिकरणे इति सूत्रेण अत्र शानच प्रत्ययः भवति पच धातोः। तदा पच शानच इत्यवस्थायाम् अनुबन्धलोपे कृते अर्थात चकारस्य हलन्त्यम् इत्यनेन शकारस्य तावत् लशक् व तद्धित इति सूत्रेण संज्ञायां तस्लोपित लोपे च जाते पच आन् इत्यवस्थायां शानचः षित्वात् अत्र कर्तरि शप् इति सूत्रेण अत्र शप् प्रत्यये अनुबन्धलोपे पच अ आन् इत्यवस्थायाम् आनेमुख इति सूत्रस्य प्रवृत्तिर्भवति। अत्र आने परे अत्र अंगसंज्ञकः भवति पच इति अर्थात् सब्विशिष्टः पच इति अंगसंज्ञकः भवति। तस्य मुगागमः भवति। यतो हि मुक् कित् वर्तते अतः आद्यन्त्यो ठगितो इस सूत्र से सहकारेण अत्र अन्त्यावयवः सन् मुगागमः भवति। अनुबन्धलोपे कृते सति पचमा आन वर्णसम्मेले पचमान स्वादिकार्ये सति पचमान इति यतिमेव यजमानः इति। अत्र उच्यते अयं यः मुक् आगमः विहितः वर्तते सः अकार मात्र भक्तः अयं मुख अदुपदेश ग्रहणेन गृह्यते इति तात्पर्यम्। अर्थात यदागमाः तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इति रीत्या अत्र अकारम् उद्दिश्य विहितः अयं मुखागमः तस्य अंगं भवति। अतः यदागमः यमुद्दिश्यागमः विहिताः तद्ग्राहकेण शास्त्रेण तद्विशिष्टाः गृह्यन्ते। मुग् विशिष्टस्य अकारस्य ग्रहणं पच घटकस्य चकार घटकस्य अकारस्य ग्रहणं भवति। तेन अत्र यत् सूत्रं वर्तते स्वरविधायकं तावत् तास्यनुदात्तेन गीददुपदेशा लसर्वधातुकम् अनुदात्तम् अन्यङ्गो इति सूत्रेण अदुपदेशत्वात् अत्र अनुदात्तता भवति। अतएव अत्र काशिकाकारः कथयति अदुपदेशग्रहणेन गृह्यते इति अदुपदेशात् इति लसार्वधातुकम् अनुदात्तं भवति। लसार्वधातुकम् अत्र भवति शानचिति। यतो हि लटः शत्रुस्थानः प्रथमासमानाधिकरण इति सूत्रेण अत्र लटस्थाने शच प्रत्ययः जातः इति कृत्वा सः लादेशः भवति शानचित्। सः अनुदात्तः भवति।
एतद् विषये उच्यते यद्येवम् आतोङ्गितः इत्ययमपि विधि प्राप्नोति। अत्र आतोङ्गितः इति सूत्रेण अत्र विधि कथं स्यात्, किञ्च करोति इदं सूत्रं, तद्विषये उच्यते यत् आतोङ्गितः इति सूत्रं तावत् तत्र कथयति यत् तत्र अतः परस्य गीताम् आकारस्य इयस्य, अत्र अकारः भवति पच घटकः, पच इत्यत्र च घटकः अकारः, तस्मात् परः गीत आकारः भवति शानच, तत्र आनच आन इत्यत्र आकारः, यतोहि अत्र शानच तिष्ठित वर्तते, एकं सूत्रं वर्तते अपि सार्वधातुकं गीतवत्, अपि सार्वधातुकं गीतवत् स्यात्, तेन अत्र गीतवत् भावः भवति। तर्हि अत्र आन घटकः आकारः, अत्र ङित् आकारः वर्तते, तस्य स्थाने अतुङ्गितः इति सूत्रेण इय इति आदेशः भवेत् इति अयं दोषः अत्र दत्तः। तदा उच्यते अत्र तु न भविष्यति, कथमिति, तपर निरदेशात् न भविष्यति। अपि च मुखि सति अध्यर्थमात्रो भवति, यदा उच्यते अयि भो तपनिर्देशात् कथं न भविष्यति, यतो यः मुगागमः विहितः वर्तते तस्य ग्रहणम् अकारेण स्यात् यदागमिति परिभाषया, तेन अदुदेशत्वं स्यात्, तर्हि कथं न भवितुमर्हति तत्र इ आदेशः आतुङ्गितः इति सूत्रेण इति प्रश्नः जागर्ति। तद्विषये उच्यते अत्र यद्यपि अकारग्रहणेन अक् इत्यस्य ग्रहणं भवति, अम् इत्यस्य आने मुक् इत्यत्र मकारः भवति, किन्तु सः कीदृशः, तत्र अध्यर्थमात्रः वर्तते, मुखि सति अर्ध्यर्थमात्रः स्यात्, अतः तपरकरणात् तस्य ग्रहणं न भवितुमर्हति, एकमात्रिकस्य ग्रहणं भवति, अतः लसार्वधातुकानुदात्तत्वमपि तर्हि न प्राप्नोति। यदा एवम् उच्यते अदुपदेशत्वात् मत्वा तत्र तत्रापि तपरकरणं वर्तते, तदा उच्यते तत्र तु दोषः नास्ति, नैष दोषः, कथमिति, उपदेशग्रहणं तत्र क्रियते, अत्र तास्यनुदात्ते निदुपदेशात् लसार्वधातुकमनुदात्तम् अन्यङोः इत्यत्र उपदेशात् इत्युक्ते अदुपदेशः, उपदेशे तत्र अकारान्तः वर्तते, अत्र शप् घटकः यः अकारः सः उदेशे एव तत्र अकारः वर्तते इति कृत्वा तत्र भवितुमर्हति, उपदेशग्रहणं तत्र क्रियते, तेन उपदेशात् ऊर्ध्वं सत्यपि कालभेदे भवितव्यम्, तत्र उपदेशावस्थायां यद्यपि सः अदन्तः वर्तते एव इति ततः तत्र मुगागमस्य प्राप्तिः भवितुमर्हति, स्वरूपी स्यात्, किन्तु अनन्तरं मुगागमः, अतः तत्र न दोषः इति यत्र समाहितवान् काशिकाकारः। अग्रे तावत् चेतित्थं नङ्गीक्रियते तर्हि पचावः पचामः इत्यत्रापि भविष्यति, अतः अत्र उपदेशग्रहणम् आदाय एव अत्र करणीयम् इत्येवं रूपेण अत्र चिन्तितम्। इत्थं विचारः एतस्मिन् सूत्रे काशिकाग्रन्थे आगतः,
अधुना वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः एतद्विषये किं चिन्तयति? भाष्यकारः अत्र तथैव स्वरविषये अत्र कथयति चेदत्र मुगागमः स्यात् तर्हि अत्र स्वरविधायकं यत् सूत्रं वर्तते तास्यनिदुपदेशात् लसार्धातुक मनुदात्तम् अन्यगो एतस्य प्रवृत्तिर्न स्यात्। मुखि स्वरे दोषः, अतः स्वरे दोषस्य सत्वात् अत्र लसार्धातुकम् अनुदात्तं न स्यात् मुखि सति। कथमिति? मध्ये मकारस्य व्यवधानात् मुखि सति स्वरे दोषः भवति। पचमानः यजमानः मुखाव्यवहितत्वात् अनुदात्तत्वं न प्राप्नोति। अत्र पुनः प्रश्नः भवति, ननु चायं मुख अदुपदेशभक्तः अदुपदेशग्रहणेन ग्राहिष्यते। अर्थात् यदागम परिभाषया मुख विशिष्टस्यापि ग्रहणं भविष्यति तेन अत्र लसार्धातुकम् अनुदात्तम् अनुज्ञोः इति सूत्रेण तास्यन दातेन यदुपदेशात् लसार्धातुकम् अनुदात्तम् अन्यगो इति सूत्रेण अत्र लसार्धातुकम् अनुदात्तं भविष्यति, न कश्चन दोषः उच्यते न सिद्ध्यति। अंगस्य मुख उच्यते विवरणान्तं चांगम, यतोहि आने मुख इति सूत्रस्य यः अर्थः वर्तते तत् दृष्ट्या अत्र चिन्त्यते। अतः परस्य ङितां क्षम्यताम् आने मुख इति सूत्रविषये, आने मुख इति सूत्रविषये तत्र कथितमेव यत् अत्र तत्र आने परतः अंगस्यातः यदि अकारान्तस्य अंगस्य इति चिन्तनीयम्। अकारान्तस्य अंगस्य मुगागमः भवति आने परे इति वक्तुं शक्यते इति मत्वा अत्र अयं प्रश्नः समागतः। अंगस्य मुच्यते विकरणान्तं चांगम। विकरणान्तं चांगम इत्युक्ते शप विशिष्टस्य पच इत्यस्य अंगसंज्ञा भवति। या प्रत्ययः शानच् प्रत्ययः अस्मात् क्रियते पच धातोः क्रियते। अत्र तावत् तदादि शब्दस्वरूपं किं भवति? पच आन इति भवति। अत्र तस्मिन् आन इति प्रत्यये परे पच एवं शप एतद् विशिष्टस्य अंगसंज्ञा भवति। अस्मात् हेतोः अंगम् अत्र भवति पच विकरण, अतएव उच्यते अत्र विकरणान्तं चांगम। सोऽयं संघातभक्तः अशक्यः अदुद्देशेन ग्रहीतुं चेत् अयं मुगागमः केवलम् अकारस्य स्यात् तर्हि अकारग्रहणेन तस्यापि ग्रहणं भवितुमर्हति यदागम परिभाष्ये। किन्तु अयं मुगागमः संघातभक्तः समुदायभक्तः अर्थात् पच इति समुदायम् उद्दिश्य मुगागमः सञ्जातः, तर्हि अदुपदेशग्रहणेन तस्य ग्रहणं न भवितुमर्हति। अतः भाष्यकारः कहते सोऽयं संघातभक्तः अशक्यः अदुपदेशग्रहणेन ग्रहीतुम्। एवं तर्हि अभक्तः करिष्यते, अभक्तः करिष्यते। या अभक्तः वर्तते अर्थात् केवलम् अकारस्य क्रियते। आने परतः अंगस्य यः अकारः तस्य मुगागमः भवति एवं रूपेण अर्थः क्रियते, न तु अंगस्य क्रियते। एवं तर्हि अभक्तः करिष्यते। अग्रे उच्यते अभक्ते च किं स्वरे दोषः भविष्यति पचमानः यजमानः। अत्र तु न भवितुमर्हति शानचः अनुदात्तत्वं। कथमिति? मुखाव्यवहितत्वात् अनुदात्तत्वं न प्राप्नोति। मध्ये मुखः व्यवधानं भवति। अस्तु तर्हि एवं क्रियते, पराधिः क्रियते। एवं तर्हि पराधिः क्रियते, पराधिः क्रियते अर्थात् अयं तत्र पराधिः कथं स्यात्? यतोहि मुख इति वर्तते
अकारात् परस्य आनि इति चेत् स्यात् तर्हि आनि इत्यस्य अनन्तरं स्यात् तर्हि मुक् इत्यस्थाने मुट् इति विधातव्यं भवेत्। तदा टित्वात् आदौ स्यात् तो पराधि चेदुच्यते तर्हि टित्वात् तस्य परादित्वं भवितुमर्हति। किन्तु परादौ क्रियमाणे किं स्यात्? परादौ दीर्घ प्रसंगः यदि पराधि क्रियते अतो दीर्घो य इति दीर्घत्वं प्राप्नोति। अत्र य प्रत्याहारे मकारस्य सत्वात् तस्मिन् परे अत्र पच घटकस्य च घटक पच इत्यत्र चकार घटकः यः आकारः तस्य दीर्घः स्यात् अतो दीर्घो य इति सूत्रेण। तर्हि पचामान इति स्यात् न तु पचमान इति स्यात्। अयं दोषः उच्यते नैष दोषः कथं? तिङ् इत्येव अतो अदन्ताङ्गस्य दीर्घः स्यात् यादौ सार्वधातुके तिङि परे नायं तिङ् प्रत्ययः अपितु कृत् प्रत्ययः तदात्र न भविष्यति। तिङ् इत्येव सिद्ध्यति तिङ् इत्येव तत् सिद्ध्यति भवतु नाम अत्र सिद्धिस्तु स्यात् किन्तु सूत्रं तर्हि विद्यते। सूत्रस्य भेदः स्यात् आने मुक् इत्यस्थाने आने मुट् इति स्यात् तर्हि किं करणीयम्? उच्यते यथा न्यासमेव अस्तु अर्थात् आने मुक् इति सूत्रस्य यत् स्वरूपं तदेव सूत्रस्वरूपम् अस्तु तावत्। तदा पुनः प्रश्नः जागर्ति ननु चोक्तं मुखि स्वरे दोषः। मुखि अत्र स्वरे दोषः स्यात् अर्थात् तास्यानुदात्ते निदुपदेशात् लसार्वधातुकम् अनुदात्तम् अन्यङ्गो इति सूत्रेण अत्र लसार्वधातुकम् आन इति अनुदात्तं न स्यात्। तदा उच्यते एतस्य परिहारः कृतः परिहृतम् एतत्। कीदृशः परिहारः? अदुपदेशभक्तः अदुपदेशग्रहणेन ग्रहीष्यते। यदा अकारस्य मुगागमः न तु अङ्गस्य तदा तु अदुपदेशग्रहणेन मुग् विशिष्टस्य ग्रहणं स्यात्। फलतः तस्मात् परस्य लसार्वधातुकस्य आन इत्यस्य अत्र सर्वानुदात्तता स्यात् इति तात्पर्यं वर्तते ग्रन्थकारस्य। अत्रापि प्रश्नः एकः भवति ननु चोक्तम् अङ्गस्य मुगुच्यते विकरणान्तं चाङ्गं स्वयं सङ्घात् वक्ता अशक्यात् उपदेशग्रहणेन ग्रहीतुं। भवता पूर्वं कथितम् अयं मुगागमः अकारस्य न भवति अपितु सम्पूर्णस्य अङ्गस्य विकरणान्तस्य अङ्गस्य भवति। तर्हि कथम् अदुपदेशग्रहणेन तस्य ग्रहणं भवितुमर्हति? अङ्गस्य मुगुच्यते विकरणान्तं चाङ्गं स्वयं सङ्घात् भक्तः अशक्यात् उपदेशग्रहणेन ग्रहीतुम् तदुच्यते अथ अयम् अभक्तः स्यात् गृह्येत अदुपदेशग्रहणेन अर्थात् सङ्घात भक्तः न स्यात् अभक्तः स्यात् अङ्गस्य यः आकारः तस्य मुक् भवति इत्येतदर्थः क्रियते यथा तत्र काकाशिकाकारेण उक्तं वर्तते। तद्रीत्या तु अदुपदेशग्रहणे तस्य ग्रहणं भवितुमिष्यति। तदा उच्यते बाढं गृह्येत अभक्तस्तर्हि भविष्यति अर्थात् तस्य उदाहरण तत्र तस्य अवयवः अभक्तः नाम अनवयवः भविष्यति। तत् कथम्? अतो य इत्यत्र अकारग्रहणं पञ्चमी निर्दिष्टम्। अतो य इत्यत्र अतः यतो हि अतः इत्यस्य अनुवृत्तिर्भवति आने मुक् इति सूत्रे तेन अतः इति पञ्चम्यन्तं वर्तते। अतः अतो येह इत्यत्र अकारग्रहणं पञ्चमी दृष्टम् अङ्गस्य इति षष्ठी निर्दिष्टं तत्र अशक्यं विविभक्तित्वात् पंचम्या अंगम विशेषयितुम् अर्थात् विशेष विशेषण भावः समान विभक्तितस्य भवति। अत्र समान विभक्तित्वं नास्ति। कथमिति? अङ्गस्य इति षष्ठ्यन्तं पदम् अतो येयः इत्यतः अनुवर्तमानं यत् अतः इति पदं तत् पंचम्यन्तम्। अत्र विभक्तित्वात् विभक्तित्वात् इत्युक्ते विभिन्न विभक्तित्वात् तत्र पंचम्या अंगम विशेषयितुम् अशक्यम् अर्थात् अतः इति अंगस्य विशेषणं न भवितुमर्हति। तत् प्रकृतम् इह अनुवर्तिष्यते। तर्हि तत् प्रकृतम् अनुवर्तनं स्यात्।
एवमपि षष्ठ्यभावान्न प्राप्नोति तत्र षष्ठी नास्ति तर्हि तत्र न भवितुमर्हेत् तदा उच्यते न कश्चन एवं भूतः दोषः आने इत्यत्र सप्तमी वर्तते अतः इति पंचम्याः षष्ठीं प्रकल्पयिष्यति तस्मिन् दृष्टे पूर्वस्य प्रायः व्याकरणशास्त्रे तत्र पंचम्याः सप्तम्याः षष्ठीं प्रकल्प्यते पंचम्याः उभय निर्देशे पंचमी निर्देशो बलीयान् इति परिभाषा अपि वर्तते किन्तु क्वचित् उभय निर्देशे सप्तमी निर्देशोऽपि बलवान् भवति इति कृत्वा अत्रापि तथैव वर्तते अंगस इति षष्ठी वर्तते अतः इति पंचमी वर्तते अतः इति पंचमं पदं तथापि आने इति यत् सप्तमं पदं तेन पंचम्याः षष्ठीं प्रकल्पयिष्यति इति भाष्यकारः स्वयं भवति कथमिति तस्मिन् दृष्टे पूर्वस्य इति सूत्रसामर्थ्यात् अनया रीत्या अंगस्य अतः मुक् भवति इत्यर्थः जायते अर्थात अंगस्य अतः इत्यत्र अवयवयवी भाव संबंधः न तो विशेष विशेषण भाव संबंधः अंग घटकः तदवयवः यः अकारः तस्य मुक् भवति इत्यर्थः संपद्यते तेन कश्चन दोषः एवं रीत्या एतस्य सूत्रस्य सम्यक् व्याख्यानं तत्र भगवता भाष्यकारेण विहितम् अग्रे तावत् सूत्रं वर्तते अष्टन आविभक्तौ इति सूत्रं वर्तते पूर्वमेतद्विषये कीदृशः विचारः वर्तते काशिकाकारस्य तद्विषये विचार्यते अष्टनो विभक्तौ परतः आकारादेशः भवति अष्टाभिः अष्टाभ्यः अष्टानाम् अष्टासु विभक्तौ परतः इत्युक्तं वर्तते अष्टानाविभक्तौ इति अष्टनः इति षष्ठ्यन्तं पदम् आ इति प्रथमान्तपदं विभक्तौ इति सप्तमं पदं विभक्तौ परे अष्टनः आकारादेशः भवति आकारादेशः कुत्र स्यात् अन्त्यस्य अन्त्यस्य भवति इति कृत्वा अष्टन आभिस् अत्र नकारस्य आत्वे अष्ट आभिस् दीर्घे कृते अष्टाभि एवमेव अष्टाभ्यः अष्टानाम् अष्टासु इत्यरूपेण तस्य प्रयोगानां सिद्धिर्भवति विभक्तौ इति किम् अत्र अष्टान् आ इत्येव स्यात् विभक्त इत्यस्य प्रत्ययः भवेत् तत्र अथवा अत्र प्रत्ययः इति प्रत्यये इत्युच्यते अष्टान् आ प्रत्यये इत्युच्यते न तु विभक्तौ तर्हि कः दोषः तदा उच्यते यत्र तद्धित प्रत्ययः तत्रापि भवितुमर्हति यदा अष्टत्वम् अष्टता अष्टानां भावः अष्टत्वम् अष्टता तस्य भावः स्तोतलो इति सूत्रेण त्वतल् प्रत्यये अत्रापि आत्वस्य प्रसक्तिः स्यात् सा न भवेत् इति कृत्वा अत्र विभक्तो इति विद्यते अग्रे तावत् उच्यते आ इति व्यक्तिनिर्देशः अयम् आ इति व्यक्तिनिर्देशः कथम् उच्यते तात्पर्यं किं वर्तते ह्रस्वः आकारः दीर्घः आकारः प्लुतः आकारः एते सर्वेपि पृथक्तया षड्विधाः वर्तन्ते ह्रस्वाकारोऽपि षड्विधः दीर्घाकारोऽपि षड्विधः प्लुताकारोऽपि षड्विधः तर्हि गुणाभेदः इति पक्षम् आदाय यद्यपि यतो हि गुणाभेदः अयमेव पक्षात्र स्यात् तर्हि आ इति विधानेन यतो हि आकारस्य विधानं नकारस्य स्थाने भवति नकारः कथं भूतः अनुनासिकः वर्तते अतः अत्रापि अनुनासिकस्य दीर्घाकारस्य प्रसक्तिः स्यात् यदा व्यक्तिपक्षात्राश्रियते तर्हि यादृशः आकारः अत्र पठितः कीदृशः पठितः सः आकारः दीर्घोदात्ता ननुनासिकः दीर्घोदात्ता ननुनासिकः यः आकारः अष्टान् आविभक्तौ तत्र पठितः तस्यैव विधानमत्र भवति अन्यथा किं स्यात् गुणाभेदः इति पक्षे
अत्र अनुनासिकस्य अर्थात दीर्घोदात्तानुनासिकस्य स न भवेत् इति कृत्वा अत्र उच्यते अ इति व्यक्तिनिर्देशोऽयम् आकृनिर्देशे तु नकारस्य स्थाने अनुनासिकाकारः स्यात् तदा उच्यते विकल्पेन अयम् आकारः भवति एतद् ज्ञापितम् अष्टनो दीर्घात् इति दीर्घग्रहणात् अत्र ज्ञाप्यते यत् अयम् आकारः आकारविधानम् इदं वैकल्पिकं वर्तते अष्टाभ्य औष इति कृतात्वनिर्देशात् अत्रापि अष्टाभ्य औष इत्यत्र दीर्घनिर्देशः वर्तते तेन अष्टभिः अष्टभ्यः इत्यपि भवति इति सिद्ध्यति तदन्तविधिश्चात्रेष्यते अत्र तदन्तविधिः अपि भवति अर्थात् अष्टनशब्दस्य भवति अष्टनशब्दान्तः यः शब्दः तस्य भवति तत्र तदन्तविधिः प्रिया अष्टौ येषां ते प्रियाष्टानः अत्र प्रियाष्टानः अत्रापि आत्वेषति प्रियाष्टानः अन्यथा प्रियाष्टानः इति स्यात् प्रियाष्टौ प्रियाष्टौ इति तथा प्रियाष्टौ इति वर्तते प्रियाष्टानः प्रियाष्टौ तत् प्रियाष्टौ प्रियाष्टानौ प्रियाष्टानः एवं तत्र स्यात् यथा पन्थाः पन्थानो पन्थानः इत्येवं रूपेण सन्ति एवं विचारः अत्र काशिकाग्रन्थे वर्तते अग्रे तावत् वयं भाष्यग्रन्थं पश्यामः भाष्यकारः कथयति अष्टन जनादिपथि मिथ्या क्षम्यताम् अष्टन जनादिपथि मथ्यात्वेषान्तरतम्यात् अनुनासिक प्रसंगः अर्थात अष्टन जनादि पथि मथि इत्येतेषु आत्वेषति अत्र आन्तरतम्यात् अनुनासिकः प्राप्नोति कथमिति अष्टन इत्यत्र अष्टन शब्दः अत्र नकारः वर्तते तस्य स्थाने अत्र अनुनासिकः आकारः स्यात् अष्टाभिः अष्टाभ्यः एवमेव जातः जातवान् अत्र जनि प्रादुर्भावे धातु अत्रापि आत्वं भवति नकारस्य आत्वं जायते तर्हि अत्रापि अनुनासिकः आकारः स्यात् जातः जातवान् अतएव जन इत्यत्र एवं जनादि जनादि इत्युक्ते अन्ये ये धातवः नकारान्तः सन्ति ते सर्वेपि अत्र गृह्यन्ते एवं पथि शब्दः पथिल् इत्यत्र आत्वं भवति पथिमथिर्विवक्षामाति सूत्रेण अतः अत्रापि यः आकारः भवति सोऽपि अनुनासिकः स्यात् एवं मथि शब्दः इत्यत्र आवश्यकः उच्यते तस्य विधानं तत्र अनुनासिक विधानं न भवितुमर्हति कथमिति चेत् यतोहि अत्र एकः विचारः अत्र आवश्यकः वर्तते अत्र नासिकाकारस्य विधानविषये यत् यः प्रश्नः अत्र समागतः तद्विषये पुनः अभेदकः इति पक्षमादाय अयं प्रश्नः उत्थापितः यतो हि अत्र अणुदिसवर्णश्चाप्रत्यय इति सूत्रस्य प्रवृत्तिः न भवितुमर्हति कथमिति चेत् अत्र अणि इत्यनेन दीर्घाकारस्य ग्रहणमेव न स्यात् यतो हि अणिदिपदेन वर्णसमाम्नाय ये वर्णाः पठिताः तेषामेव ग्रहणं स्यात् न च दीर्घाकारः पठितः चेदुच्यते प्रत्याहारस्तद्वाच्ये निरूढा लक्षणा इति कृत्वा अत्र अणितेन दीर्घाकारस्यापि ग्रहणसात् न वक्तुं शक्यते यतोहि यदा प्रत्याहारत्वेन अणप्रत्याहारः गृह्यते तद्घटकः अत्र तद्वाच्यः अत्र ह्रस्वः आकारः वर्तते तद्वाच्यः दीर्घादयः नैव सन्ति अकारस्यापि तत्र ह्रस्वाकारस्यापि ये वर्णाः तत्र सवर्णाः तेपि न सन्ति कथमिति तस्य बोधकं तु अणिदिसूत्रमेव यदा अणिदिसूत्रस्य
तावत् अर्थबोधः एव न जातः तर्हि कथम् अत्र एतस्मिन् सूत्रे तादृशः व्यवहारः भवितुमर्हति। यतो हि यथा पूर्वम् उक्तमासीत् अ इ उ रि लृ ए ओ ऐ औ एते वर्णाः तावत् एकमात्रिकाः अननुनासिकाः उदात्ताश्च पठितास्सन्ति। अस्माद्धेतोः ह्रस्वोदात्तानुनासिकः ह्रस्वोदात्ताननुनासिकाः एव एते वर्णाः सन्ति इति कृत्वा अत्र अणवाच्य अकारेण तदवाच्यानाम् अग्रहणात् दीर्घादीनां स्वतः ग्रहणं न भवितुमर्हति इति तात्पर्यं वर्तते। फलतः अत्र दीर्घादि तत्र अनेन आकारेण अत्र दीर्घोदात्तानुनासिकस्य भेदस्य ग्रहणाभावे तस्य प्राप्तिरेव नास्ति। तो प्राप्त्यभावात् तत्र शङ्काभावः इति वक्तुं शक्यते। अदेव अत्र भाष्यकारः तद्विषयमादाय कथयति सिद्धम् अनर्थत्वात्। सिद्धमेतत् कथम् अनर्थत्वात्। प्रश्नः भवति कथम् अनर्थत्वम्। यदि प्रत्याहारे तद्वाच्यवाचिनिरूढा इति कृत्वा तस्यापि ग्रहणं भवितुमर्हेत् उच्यते। अणसवर्णान् ग्रहणात् इत्युच्यते न च आकारः अणसवर्णान् गृह्णाति किन्तु दीर्घाकारः अण एव नास्ति अथवा उच्चारण सामर्थ्यात् वा यादृशम् उच्चारणम् अथवा इति कथम् उक्तं वर्तते उच्चारण सामर्थ्यात् वा तात्पर्यं भवतु न अद्य अनर्थत्वं वर्तते। किन्तु अत्र गुणाभेदकः इति पक्षं यदा पक्षः आश्रियते चेत् तर्हि तद्रीत्या तु दीर्घाकारस्य ये गुणाः अनुनासिकत्वरूपाः तेषामपि ग्रहणं भवितुमर्हेत्। अनया रीत्या अननुनासिकस्य यथा अनुनासिकस्य दीर्घाकारस्य उदात्तस्य विधानं भवति एवमेव दीर्घोदात्तस्य अनुनासिकस्य विधानं भवितुमर्हेत् इति विषयमादाय अत्र उच्चारण सामर्थ्यात् वा यत् उच्चारण सामर्थ्यात् इत्यस्य कथनस्य कः आशयः। यदा अयमेव पक्षः आकारः इति व्यक्तिनिर्देशः इति काशिकाकारेण उक्तमासीत्। उच्चारण सामर्थ्यः इत्यस्य यादृशस्य वर्णस्य उच्चारणं सूत्रे वर्तते तादृशस्य विधानं भवितुमर्हति। अतएव अत्र अथवा शुद्धोच्चारण सामर्थ्यात् भविष्यति तदा उच्यते नैतौ स्तः परिहारो उच्चारण सामर्थ्याद् वा अनर्थत्वाद् वा इति यौ परिहारौ अत्र कथितौ वर्तेते तौ परिहारौ तर्कसंगतौ नास्तः। अतएव नैतौ स्तः परिहारो यत्तावदुच्यते अनर्थत्वात् इति न ब्रूमः अणसवर्णान् गृह्णाति। कथं तर्हि तपरस्तत्कालस्य इति सूत्रेण तत्र तादृशस्य ग्रहणं भवति। यदप्युच्यते उच्चारणसामर्थ्याद् वा तर्हि अस्ति अन्यत् उच्चारणे प्रयोजनं। किमस्ति उत्तरार्थं रायो हलि इत्यत्रापि एतस्य आकारस्य परिहारः भवति। अस्माद्धेतोः तत्र उत्तरार्थम् एतस्य प्रयोजनं वर्तते दीर्घाकारस्य। अतः उच्चारण सामर्थ्यात् इति कथनं तदैव शोभनं स्यात् यदा एतस्य आकारग्रहणस्य व्यर्थता जायेत। अत्र व्यर्थतैव नास्ति। तत्र उत्तरसूत्रे रायुहलि इति सूत्रे तस्य अनुवृत्त्यर्थम् एतत् आवश्यकं भवति। एवं तर्हि नेमौ पृथक् परिहारो पृथक् पृथक् एतौ परिहारो न भवति। तर्हि किं करणीयं तदा उच्यते एकः परिहारः अत्र वर्तते। कश्च एकः परिहारः एकः परिहारोऽयं सिद्धम् अनर्थत्वात् उच्चारण सामर्थ्यात्। तात्पर्यं वर्तते एतौ भिन्नौ भिन्नौ परिहारौ न भवतः
अपितु अयम समुदायः परिहारः सिद्धम अनर्थत्वात् उच्चारण सामर्थ्यात् एक ही परिहार बहुत नहीं अनर्थत्वात् सिद्धम इत्यवक्तुं उच्चारण सामर्थ्यात् वा सिद्धम इत्यवक्तुं शक्यते ये तावत् अष्टाभ्यः इति अनर्थत्वात् सिद्धम जातः जातवान् पंथाः मंथाः उच्चारण सामर्थ्यात् तत्र भवति यद्येवं पृथक् परिहारयोः अपि न दोषः यो यत्र परिहारस्य तत्र भविष्यति तात्पर्यं किं वर्तते अनेके उपायाः भवन्ति किन्तु एक एव उपायः सर्वत्र न भवेत् भिन्नोऽपि उपायः तत् क्वचित् प्रवर्तेत क्वचित् तत्र अपरः उपायः प्रवर्तते कृत्वा अत्र भाष्यकारः यत् कथयति अष्टाभिः इत्यत्र तु अनर्थत्वात् अयम् उपायः प्रवर्तते अयं परिहारः भवति जातः जातवान् पंथाः मंथाः तत्र उच्चारणसामर्थ्यः तत्र तथा भवितुमर्हति एवं रूपेण पृथक् परिहारोरपि न दोषः यो यत्र परिहारः यः परिहारः यत्र आवश्यकः स परिहारः तत्र आश्रियते एवं रूपेण अतीव शोभनतया अत्र एतस्य विचारः सूत्रस्य सञ्जातः भाष्यग्रन्थे अधुना तत्र अपरं सूत्रं वर्तते युष्मदस्मदो रनादेशे एतस्य सूत्रस्य विषये काशिकाकारः तावत् कथयति युष्मदस्मत् इत्येतयोः अनादेशे विभक्तौ परतः आकारादेशः भवति तात्पर्यं युष्मदस्मदो रणादेशे तत्रापि इष्टानाभिभक्तो इति सूत्रात् आ इत्यस्य अनुवृत्तिर्भवति तत्र विभक्तो इत्यस्यापि भवति अत्र युष्मदस्मदो रणादेशे अनादेशे इति तत्र तत्र विभक्तेः विशेषणम् अनादेशः इति अर्थात् युष्मदस्मदयोः युष्मदस्मद् इत्यनयोः अनादेशे विभक्तौ परतः आकारादेशः भवति यथा युष्माभिः अस्माभिः युष्मासु अस्मासु अत्र युष्मत् शब्दाभिः विभक्ति अस्मत् शब्दाभिः विभक्ति युष्मत् शब्दाः सुप् विभक्ति अस्मत् शब्दाः सुप् विभक्ति अत्र अन्त्यः भवति दकारः तस्य आकारादेशः भवति अनेन सूत्रेण सवर्णदीर्घे च कृते सति युष्माभिः अस्माभिः युष्मासु अस्मासु इति जायते अनादेश इत्युच्यते युष्मत् अस्मत् अत्र तु विभक्तेः अत् इति आदेशः सञ्जातः अस्मात् हेतु अत्र युष्मद् घटकस्य दकारस्य अत्र आत्मं न भवति तेन शेषे लोपः सति अत्र युष्मत् अस्मत् इति रूपं जायते हलि इत्यधिकारादपि अत्र न स्यात् उत्तरत्र तु अनादेशग्रहणेन प्रयोजनं योचि इति तद् इहैव क्रियते हलि इत्यधिकारादपि अत्र अर्थात इष्टं तत्र न भवति उत्तरत्र तु अनादेशग्रहणेन प्रयोजनं योचि इति अर्थात योचि इत्यत्र तात्पर्यं वर्तते भवतु नाम हलिग्रहणं किन्तु यस्य यत्र प्राप्तिः भवति तेन सूत्रेण तादृशं कार्यं क्रियते तद् इहैव क्रियते अन्यत्र न क्रियते योचि इत्यत्र प्रयोजनं तत्र दत्तं वर्तते तत्र यदा अत्र व्यासः अभ्यम् इति आदेशः यत्र भवति तत्र हलादीनास्तत्र भवति योचि इत्यत्र यत्वे कृते कथं स्यात् यत् त्वया मया इति भवति तदा उच्यते शेषो लोपः इति शेष व्यवस्थार्थं तत्र वर्तते एवं रूपेण अयं विचारः अत्र समागतः अस्तु तर्हि भाष्यग्रन्थं वयं पश्यामः भाष्यकारः अत्र किं कथयति भाष्यकारः कथयति युष्मदस्मदो रनादेशे इति सूत्रे रायो हलि इति सूत्रात् हलि इत्यस्य ग्रहणं भवति
तेन हलादौ विभक्तौ परे इत्यर्थः जाते। अनादेश ग्रहणं शक्यं कर्तुं कथं हलित्यनुव्रते। अत्र अनादेश ग्रहणस्य आवश्यकता नास्ति। युष्मदस्मदोः इत्येव सूत्रमस्ति। अनन्तरं किं भवेत्, अत्र रायोलिति हलि आगच्छेत्। अष्टानाभियुक्तति आ इत्यस्य विभक्त इत्यस्य अनुवृत्तिर्भवति। तेन युष्मदस्मदोः हलादौ विभक्तौ परे आकारान्तादेशः भवति इत्यर्थः सम्पद्येते। तेन सर्वं कार्यं स्यात्। अनादेशिति कथनस्य आवश्यकता नास्ति इति वक्ति भाष्यकारः। अनादेशग्रहणं शक्यं कर्तुं कथं हलित्यनुवर्तते उच्यते। न च आदेशः हलादिः अस्ति। कश्चन आदेशः हलादिः नास्ति। सर्वेपि आदेशाः अजादयः सन्ति इति कथनस्य अर्थः। तदेतत् अनादेशग्रहणं तिष्ठतु तावत् सान्यासिकम्। तत्र न च आदेशः हलादिरस्ति। आदेशः हलादिः नास्ति। अत इति कृत्वा अनादेशे कथनस्य आवश्यकता वर्तते न वा उच्यते। तत् अनादेशग्रहणं तिष्ठतु तावत् सान्यासिकम् अत्र विचार्यते। तात्पर्यं किं वर्तते, उत्तरत्र एतस्य उपयोगः भवति। यतोहि योच् इति यत्त्वम् आदेशे अजादौ न स्यात् इति कृत्वा अनादेशे इत्युक्तं वर्तते। तेन शेषे लोप इति शेष व्यवस्थार्थम् इति वर्तते। तात्पर्यं वर्तते अनादेशे इत्यपि आवश्यकं वर्तते। अन्यथा हलादौ योच् इत्यत्र त्वयामय इत्यत्र दोषः स्यात् तन्न भवेत् इति कृत्वा अत्र भवति। अतएव अत्र उक्तं वर्तते तदेतत् अनादेशग्रहणं तिष्ठतु तावत् सान्यासिकम्। सान्यासिकम् इत्युक्ते तद् विषये कार्यसिद्ध्यर्थम् इत्यादि। अग्रे तावत् सूत्रं वर्तते यस्य विषये चर्चैव पूर्वमागता वर्तते। तत्सूत्रमस्ति योच् इति। योच् इति सूत्रस्य व्याख्यानविषये तावत् काशिकाकारः भवति। अजादौ विभक्तौ अनादेशे युष्मदस्मदोः यकारादेशः भवति त्वया मया। अत्रापि अनजादौ विभक्तौ वर्तते। अनजादौ अत्र योच् इत्यत्रापि अनादेशे इत्यस्य अनुवृत्तिर्भवति। एवमेव एतदर्थम् अत्र एतत् सूत्रस्य आवश्यकता अनादेशे इति ग्रहणस्य आवश्यकता वर्तते। अतएव अजादौ विभक्तौ अनादेशे अनादेशे विभक्तौ अजादौ अनादेशे विभक्तौ युष्मदस्मदोः यकारादेशः भवति इति कृत्वा तदर्थम् अत्र वर्तते। त्वया मया त्वयि मयि युवयोः आवयोः अचि इति किं युवाभ्याम् आवयम् अत्र हलादि विभक्ति अतः भवति। अत्र युष्मदस्मदोः हलादे इत्यत्र यदि हल इत्यनुवर्तते शक्यम् अचि इत्येतत् तत् क्रियते विस्पष्टार्थम्। अत्रापि तद्विषये अत्र काशिकाकारोऽपि कथितवान्। अनादेशे इत्येव तद् गच्छति मद् गच्छति इति भवति। अनादेशग्रहणम् अत्र आवश्यकं वर्तते। एवम् अत्र प्रतिपादितं। भाष्यकारः कथयति योच् इत्यत्र अधिग्रहणं शक्यं कर्तुम्। अधिग्रहणं शक्यं कथम्, अविशेषेण यत्त्वम् उत्सर्गः तस्य हलादौ आत्मम् अपवादः। अर्थात अष्टानाविभक्तौ इत्यत्र विभक्तौ इत्यनुवर्तते। अथ च युष्मदोसरणादेशे हलित्यस्य अनुवृत्तिर्वर्तते। तर्हि अधिग्रहणस्य आवश्यकता न अस्ति। कथम्, अविशेषेण यत्त्वम् उत्सर्गतः स्यात् तस्य हलादौ। तत्र तात्पर्यं किं वर्तते, युष्मदस्मदोः अनादेशे विभक्तौ परतः यकारादेशः भवति इति सूत्रार्थः। एतस्य प्राप्तिः सर्वत्र भवति। युवाभ्याम् आवाभ्याम् इत्यत्रापि स्यात्। एवं युष्माभिः अस्माभिः इत्यत्रापि स्यात्। तर्हि अत्र भवेन् न भवेद् वा कथं स्यात्, तर्हि उच्यते अत्र योच् इति सामान्यं शास्त्रं, युष्मदस्मदोरनादेशे इति विशेषशास्त्रं। विशेषशास्त्रेण अर्थात् अपवादशास्त्रेण उत्सर्गशास्त्रस्य बाधा भवति। अतः योच् इति सूत्रं प्रबाध्य हलादौ विभक्तौ परे अत्र आकारादेशः स्यात्।
अजादो विभक्तो परे यकारादेशः स्यात् इति न कश्चन दोषः, अतः अजग्रहणं शक्यं कर्तुम् इति रीत्या अत्र अजग्रहणस्य प्रत्याख्यानं भगवान् भाष्यकारः विदधाति। अत्र प्रश्नः भवति, अत्र अजग्रहणस्य प्रत्याख्यानं भवितुम् अर्हति वा न वा इत्यत्र विचारः करणीयः। एतद् विषये अत्र कैयटः किञ्चित् वदति, अतः कैयट ग्रन्थोऽपि अवलोकनीयः। अनादिष्टायां विभक्तौ विधीयमानं यत्त्वम् उत्सर्गः, हलादौ तु आत्वम् अपवादः। आदेशे तु लोप इति असंकरेण आत्वयत्वलोपाः सिद्ध्यन्ति। अजग्रहणे क्रियमानेऽपि अनादेशग्रहणं यत्त्वलोपयोः विषयविभागार्थं कर्तव्यम् इति अनादेशग्रहणाश्रयेण अजग्रहणम् उत्तरत्र वर्तते। शेषग्रहणं प्रत्याख्यातम्, अतः शेषे लोप इति अत्र शेषग्रहणं प्रत्याख्यातं भवति, अजग्रहणं प्रत्याख्यातं न भवति इति भाष्यकारस्य आशयः इति कैयटः वदति। अतः एतस्य प्रत्याख्यानं न भवति। नागेशः अपि तथैव कथयति, अनादेशग्रहणं तु सर्वथा आवश्यकम् इति ग्रहणम् आश्रित्य तन्न प्रत्याख्यातम्। अतः भाष्यकारः यत् प्रत्याख्यानम् अत्र कृतवान् तद्विषये अजग्रहणस्य प्रयोजनं कैयटोऽपि वक्ति नागेशो वक्ति। तर्हि भाष्यकारः इत्थं कथं कथितवान् अजग्रहणं शक्यं कर्तुम्? एतस्य तात्पर्यम् अत्र विचारणीयमस्ति। यतोहि चेत् भाष्यकारस्य तात्पर्यं तत्प्रत्याख्याने वर्तते, तर्हि भाष्यविरुद्धतया कैयटस्य नागेशस्य कथनं कथम् उचितं वर्तते इति तावत् अत्र चिन्तनीयम्। वस्तुतः यदा अनादेशे नोच्यते तदा अजग्रहणं शक्यं कर्तुम्, या अनादेशे उच्यते चेत् तर्हि अजग्रहणं शक्यं कर्तुम् इति विचार्य अत्र कथितं वर्तते। वस्तुतः भाष्यकारस्य इयम् उक्तिः या वर्तते तत्र प्रत्याख्याने तात्पर्यं नास्ति, अपि तु पूर्वसूत्रे अनादेशे इत्यस्यापि ग्रहणं करणीयम् इति विषये वर्तते। अतएव तत्र भाष्यकारेण उक्तं तदेतत् अनादेशग्रहणं तिष्ठतु तावत् सान्यासिकम् इत्युक्तवान् भाष्यकारः। तो अनया रीत्या अत्र शेषलोपाग्रे यत् सूत्रं वर्तते तत्र शेषे इति प्रत्याख्यानं करणीयं। भाष्यकारोऽपि तथा वदति, तत् भाष्यविषये वयं कथयामः। अधुना तत्र शेषे लोप इति सूत्रविषयेपि चिन्तनीयमस्ति। शेषे लोप इति सूत्रविषये तावत् काशिकाकारः वदति यत् शेषे विभक्तौ युष्मदस्मदोः लोपः भवति। शेषे विभक्तौ युष्मदस्मदोः लोपः भवति। प्रश्नः भवति, अयं शेष पदार्थः कः? को नाम शेषः? अत्र तु प्रश्नः भवत्येव। यतोहि यद्यपि उक्तादन्याशेषः इति रीत्या शेषपदार्थः व्याख्यातः वर्तते सर्वत्र, पुनरपि अत्र कथं कश्च शेषः? तदा उच्यते यत्र आकारः मकारश्च न विहितः, अर्थात् युष्मदस्मदोरनादेशसूत्रेण आकारस्य विधानं यत्र नास्ति, अपि च योचिति सूत्रेण यकारस्यापि विधानं नास्ति, तथा भूतः यः स्थलविशेषः तत्र लोपः भवति युष्मदस्मदोः। अतएव अत्र कश्च शेषः यत्र आकारः यकारश्च न विहितः। अग्रे तावत् एका कारिकापि उत्थापिता वर्तते। पंचम्याश्च चतुर्थ्याश्च षष्ठी प्रथमयोरपि यान्यद्विवचनान्यत्र तेषु लोपो विधीयते। पंचम्याश्च चतुर्थ्याश्च षष्ठी प्रथमयोरपि
यानि अद्विवचनानि अत्र तेषु लोपः विधीयते। पंचमी विभक्ति विषय, चतुर्थी विभक्ति, षष्ठी प्रथमयोः। यदा अत्र त्वम् अहम्, अत्र प्रथमा विभक्ति वर्तते। अत्रापि शेषलोपः इति सूत्रस्य प्रवृत्तिः भवति। एवं यूयं वदम् इत्यत्र भवति। पंचमी विषये षष्ठी प्रथमा कथितवान्। पंचमी चतुर्थी षष्ठी प्रथमा एताः तावत् चतस्रः विभक्तयः सन्ति। येषु शेषलोपः इति सूत्रस्य प्रवृत्तिः भवति। प्रथमा विभक्तौ तावत् त्वम् अहं यूयं वयम्। चतुर्थी विभक्तौ तावत् तुभ्यं मह्यं युष्मभ्यम् अस्मभ्यं। पंचमी विभक्तौ तावत् त्वत् मत् युष्मत् अस्मत्। षष्ठी विभक्तौ तावत् तव मम युष्माकम् अस्माकम्। एतेषु पंचमी प्रथमा चतुर्थी पंचमी षष्ठी विभक्तिषु विषये एव एतस्य शेषे लोप इति सूत्रस्य प्रवृत्तिर्भवति इति प्रतिपादितम्। तर्हि शेषग्रहणं किमर्थं वर्तते? शेषग्रहणं विस्पष्टार्थम्। शेषे लोपे कृते स्त्रियां टाप् कस्मात् न भवति? त्वं ब्राह्मणी अहं ब्राह्मणी इति तु प्रश्नः जागर्ति। यदा अत्र युष्मत् शब्दः, अत्र दकारस्य अन्तस्य शेषलोपे लोपः भवति। मकारान्तभागस्य त्व इति आदेशः भवति। तेन त्व इति अकारान्तः शब्दः जायते। तर्हि स्त्रीत्ववीक्षायां त्वं ब्राह्मणी इत्यत्र त्व शब्दः स्त्रीवाची भवति। तर्हि अत्र टाप् स्यात्। शेषे लोपे कृते स्यां टाप् कस्मात् न भवति इति प्रश्नः। त्वं ब्राह्मणी अहं ब्राह्मणी। तर्हि अत्र उत्तरद्वयम् अत्र दत्तं वर्तते। प्रथमम् उत्तरं वर्तते सन्निपातलक्षणो विधिर्निमित्तं तद्विघातस्य। सन्निपातलक्षणपरिभाषया अत्र टाप् न भवति। एकं समाधानम्। अपरं समाधानं वर्तते अलिङ्गे युष्मदस्मभिः। युष्मद् अस्मद् शब्दयोः तत्र किमपि प्रधानं लिङ्गं न भवति। सर्वेषु लिङ्गेषु तत्र एतेषां तथैव रूपं जायते। एवं रूपेण अत्र द्वितीयं समाधानं दत्तं। केचन अत्र तृतीयं समाधानमपि कथयन्ति। केचित् तु शेषे लोपं टिलोपम् इच्छन्ति। शेषे लोप इत्यत्र टिलोपः भवति। कथं? वक्ष्यमाणादेशापेक्षा शेषः। यतो शेष पदार्थः वक्ष्यमाणादेशापेक्षा शेषः। ते च आदेशाः म पर्यन्तस्य विधीयन्ते। तत्र त्वम इत्यादयः आदेशाः म पर्यन्तस्य भवन्ति। तो म पर्यन्तात् यः अन्यः भागः स एव शेषः। तत्र यथा अद् इति भवति, स च अद् कीदृशः? टी रूपः वर्तते। अतः अत्र अयं लोपः टिलोपः भवति इत्येवं रूपेण एतस्य व्याख्यानं कृतवान्। अस्तु, तावत् काशिकाकारेण अयं विषयः सम्यक् उपपादितः। पश्यामस्तावत् भाष्यग्रन्थं। भाष्यकारः एतद्विषये किं कथयति? भाष्यकारः अत्रापि कथयति शेषग्रहणं शक्यं कर्तुं। शेषग्रहणस्य आवश्यकता नास्ति, लोपः एवं करणीयः। लोपः इति कथनेन अलोन्त्यस्य इति सहकारेण अन्त्यस्य लोपः स्यात्। शेषे लोपित कथनस्य आवश्यकता न। कथम्? अविशेषेण लोपः उत्सर्गः तस्य अजादौ यत्त्वम् अपवादः हलादौ आत्त्वम् अपवादः। तर्हि शेषत्वात् तत्र यः तत्र शेष कथनस्य आवश्यकता एव नास्ति। येषां विशेषेषतनुते अबाधत्वादेव से इदं सूत्रं बाधित्वा ते स्युः तदमत्र शेषग्रहणम् इति रीत्या शेषग्रहणं तत्र प्रत्याख्यातं भवति भाष्यकाररीत्या। अत्रापि तावत् कैयटग्रन्थावलोकनीयः।
विभक्तौ इत्यधिकारात् विभक्ति मात्रे लोपः विधीयमानः उत्सर्गः भवति तस्य अनादेशे विभक्तौ यत्त्वम् अपवादः यत्तस्यापि हलादौ आत्मम् अपवादः शेषग्रहणं पूर्वत्र च अजग्रहणमन्त्रेण विषय विभागेन कार्यत्रय सिद्धिः शेषग्रहणं पूर्वत्र च अजग्रहणमन्तरेण अर्थात पूर्वत्र अर्थात योच इति सूत्रे यदा अजग्रहणं न क्रियते केवलं यः इत्येव सूत्रं क्रियते तदापि विषय विभागेन कार्यत्रय सिद्धिः भवति अत्र तस्याजादुत हलादौ आत्मविधान सामर्थ्यात् लभ्यमेतत् अत्र एतद्विषये किञ्चित् चिन्तनं नागेशस्य वर्तते नागेशः अत्र कथयति शेषस्य लोपः इत्येतदर्थमपि न सन्निपातपरिभाषया टावभावसिद्ध्या फलाभावात् अतः शेषस्य अत्र लोपस्य आवश्यकता नास्ति एतत्सूत्रत्रयोक्तः एव सिद्धान्तः भाष्यकृतोक्तत्वात् भ्यसो अभ्यम शेषो लोपः तदादीनां इति सूत्रे तु एकदेशोक्तिर्वार्तिकारोक्ति व्याख्या मात्रम् इत्याह तात्पर्यं वर्तते अत्र नागेशदृष्ट्या शेषलोपिते शेषग्रहणस्य आवश्यकता वर्तते एव अत्र यत् प्रत्याख्यानं वर्तते तर्तवार्तिकग्रन्थानुवादरूपमेव प्रत्याख्यानं न तु भाष्यदृष्ट्या प्रत्याख्यानम् इति आशयः नागेशस्य वर्तते इति कृत्वा एतस्यापि सूत्रस्य सूत्रघटकस्य शेषपदार्थस्य तत्र तावत् प्रत्याख्यानं न भवति एवं रूपेण अत्रापि ज्ञातव्यं वर्तते इत्थम् अद्य एतानि तावत् आनेमुख अष्टानाविभक्तौ युष्मदस्मदोरनादेशे योचि शेषे लोपः इति सूत्राणि व्याख्यातानि सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।